तीन बच्चों लाड्या देवी बाला कवर्णा भव सुपरी प्राणशक्ति पराना इति उसमें परा वह परा नः, अत्र परार्थम वह और स्वात्मार्थम पर। हाँ। अच्छा ये शांत तो रक्तांबोधिस्त रक्त वर्णम रक्त रक्त वर्णम अंबोधि समुद्रम भावयित्वा तस्य मध्ये पीतवर्णे पोते तस्य मध्ये अरुणसरोजः अरुणवर्ण कमलपुष्पं विभाव्य संचिन्य तस्य कन्निकायां भगवत्याः प्राणशक्त्याः ध्यानं क्रियते। की देवी सा भगवती पाश अंकुश पाशांकुश और धनुरोत कोदंड एक शुद्ध भव कोदंड और अंक पंचबाणान इति यावत् सामान्यम्। किन्तु प्राणशक्ति सा ललितांबिका पराम्बा एव प्राणशक्ति रूपेण भवति। परा स्तोत्रे वर्तते वारायि त्वमशेष जन्तुषु पुनः प्राणात्मिका स्पन्दसे शक्ति व्याप्य चराचरात्मकमिथं चराचरात्मक चराचरात्ममखिलं त्वामेतदभ्यर्थये। तो प्राणशक्ति रूपेण निखिल निखिल प्राणी समुदाये एका एव प्राण रूपेण भगवती एव स्फुरति। तो अत्र पंचबाणान् बिभ्राणा कपालम असृग भवति रक्तम रक्तपूरितं कपालम और गुणनिका गुणनिका बिभ्राणा कपालम त्रिनयन लसितं पीनवक्षोरुहाढ्याम् अत्र ध्याने पाशं कोदण्डमेक्षुद्भव गुणमपि अर्थात पाशांकुश धनुर्बाण पासा अभी जब थी ये गुणनिका मालिका जपमाली की जपमालिका तत्र मूलाधारात् अकारादि वदति चिदग्निकुण्डात् मातृकाक्षराणां समुद्भवः भवति प्राणशक्त्याः संयुक्ता तत्र वदति यासां मित्रावरणो सदनादुच्चरन्तीं त्रिषष्टिं वर्णानत्र प्रकटकरणै प्राणसंगा प्रसूतान्। प्राणसंगात् चिदग्निः प्राणश्च संयोगेन अकारादि अक्षराणां समुद्भवः भवति। अत एव गुणम् इति अकारादि अक्षराणां मातृकाक्षराणां निदानं भवति गुणनिका मालिका। और ये असृक्कपालं भवति प्राणस्य निदानम् असृक्कपालं प्राणस्य निदानं भवति। तद्वद् पाशः भवति पाशः भवति इच्छाशक्तिः अंकुशः ज्ञानशक्तिः और धनुर्बाणाः भवन्ति क्रियाशक्ति ज्ञान इच्छा क्रियाशक्ति तदनन्तरं प्राणशक्तिः मातृकाक्षराणि येषां संयोजयित्री भवति भगवती प्राणशक्ति सा एव प्राणशक्ति परा मातृका प्राणशक्ति बंधना इति भर्तृहरि वाक्यमपि वर्तते ब्रह्मकाण्डे सा एव प्राणशक्तिः देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः परा वः ध्याता ध्यात्वा देवीमेवं प्रजपेतलक्षं मनुं समाहितधीः आजेनान्ते जुहुयात् चरुणा वा तद्धरांसतो मन्त्रैः। तो अत्र देव्याः प्रसादनार्थम् एकलक्ष प्राणशक्ति जपं क्रियते प्राणमन्त्रस्य जपः क्रियते। प्राणमन्त्रस्य तावत् अकारादि हृल्लेखा आम् अथ पाशबीजेन अंकुशबीजेन पुटिता हृल्लेखा एव भवति प्राणशक्ति प्राणबीजम्। अस्य एकलक्ष जपेन समाहितेन मनसा आज्येन सर्वान्ते तद्दशांशतः अर्थात् दशसहस्रं भवति अस्य जपः होमः शाक्ते पीठे देवीं षट्कोणस्थैः प्रजेश हरिरुदरैः वाणी लक्ष्मी गिरिजा सहितैरङ्गैश्च मातृलोकेशैः प्रजपेत चतुर्भिरेव चतुरावरणापेतं भवति भगवत्याः प्राण प्राणशक्ति रूपिण्याः मण्डलम्। तो तत्र षट्कोणस्थं शाक्ते पीठे देवीं षट्कोणस्थे ये षट्कोणे प्रजेश हरिरुद्रैः अर्थात एक ब्रह्मा विष्णुः रुद्रः वाणी लक्ष्मी गिरिजा एवं षट्कोणेषु ये देवताः एतेषां शक्तयः मातृलोकेशः मातृब्राह्म्यादिमातृकाः तदनन्तरं लोकेशः मातॄणां ब्रह्मादिमातृका तृतीया वर्णे
चतुर्थे आवरणे लोकेश इन्द्रादिदिक्पालाः प्रयजे चतुर्भिरेवं परिवारेण नित्यमेव मन्त्रितमा। यथा श्रीविद्याङ्गत्वेन प्राणप्रतिष्ठादिसमये शरीरस्य भूतशुद्धि इत्यस्य अनन्तरं आत्मनः प्राणप्रतिष्ठा भवति। यद्वा वह्निः स्थण्डिलादौ वह्निं संस्थाप्य अग्न्याधानानन्तरम् अपि तत्र प्राणप्रतिष्ठादिकं क्रियते। गर्भाधानादिसंस्काराः भवन्ति। एवमेव स्वशरीरे अपि प्राणप्रतिष्ठायाः अनन्तरं भवति। प्राणप्रतिष्ठायाः अनन्तरं तदनन्तरं तजपि चतुर्भिरेवं परिवारितैः नित्यमेव मन्त्रितमः। केवलं स्वतन्त्रोपासना। ये प्राणशक्ति मात्रम् एव अभ्युपास्य प्राणशक्तेः उपासनां विधाय अपि एक नारायण देव्याः अनुग्रहः प्राप्यते। तो एका सती भगवती तत्र ग्रामदग्धः ग्रामेकदेशे दग्धः ग्रामदग्धः इति न्यायेन एक प्राणशक्तिमात्रम् अवलम्ब्य अन्यथापि तन्त्रे प्राणशक्तिः भवति। यदा श्रीचक्रस्य अर्चनम् अस्मदादिभिः क्रियते तत्र अस्य अनन्तरं मणिमयगृहराजस्य तत्र प्राकाराः सन्ति। किं मुक्तारत्नप्राकार विद्रुमरत्नप्राकाराः प्राकाराः इन्द्रनीलरत्नप्राकाराः प्राकाराणाम् अभ्यन्तरे भवति अमृतवापिका विमर्शवापिका और आनन्दवापिका। आनन्दवापिकायां भवति ताराम्बिका, विमर्शवापिकायां भवति वाराही अम्बा और अमृतवापिकायां भवति गणेश्वरः भगवान् गणेशः। तत्र ताराम्बिकायाः एवं ध्यानं भवति। नौकासिंहासनासीना तत्र अमृतवापिकायाम् आनन्दवापिकायां भगवती पराम्बा प्राणशक्त्यात्मिका एवं विधा भवति। सा च 10 युवतीभिः प्राणशक्तीनां निदानभूता प्राणापान व्यान उदान समान नागकूर्म कृकल देवदत्त धनंजयाख्याभिः 10 शक्तिभिः परिवृता। किं दिग्वसनाः रक्तवर्णाः भगवत्या परितः खेलन्ति आनन्दोल्लासविलासहासेषु मगनाः ध्यायन्ते। तो एवं विधः ध्यानं भगवत्या वर्तते तन्त्रराजतन्त्रे। तत्र ताराम्बिकाया कुरुकुल्ला बलिदेवतायाः प्राधान्येन एवं विधध्यानं वर्तते। अत्र केवलं स्वतन्त्रोपास्तौ भगवत्याः षट्कोणे तदनन्तरं अष्टकोणे अष्टदलेषु ब्राह्मी माहेश्वरी कौमारी वैष्णवी इत्यादीनां तदनन्तरं इन्द्राग्नि यम निरति वरुण इत्यादि स्वतन्त्रोपास्तौ एवं विधं यन्त्रं परिकल्प्य तस्याभ्यन्तरे कर्णिकायां तस्य कर्णिकायां भगवतीम् उपविष्टां विभाव्य तस्याः पूजन अर्चनादिकं कुर्यात्। तत्र यथा ग्रामेकदग्धे ग्रामदग्धः इति उच्यते। अनेन न्यायेन एकया एव पराम्बिकायाः प्राणात्मिकायाः उपासनया सम्पूर्णा विश्वरूपा भगवती महात्रिपुरसुन्दरी सन्दर्भिता भवति। तो तत्र श्रीचक्रार्चनं किमर्थं कुर्यात् प्राणशक्तिरेव तावत् उपासना स्यात्। तत्र अधिकस्याधिकं फलं मातुः उपासनया किमपि करिष्ये मातुः प्रसादसिद्ध्यर्थं श्रीचक्रार्चनम् अपि विहितम् एव। एवं संसिद्धमनोः वश्याद्यान्यारभेत कर्माणि। तो एवं प्राणशक्ति यस्य प्राणमनोः साध्यते प्राणमनुं संसाध्य वश्यादिकर्माणि कुर्यात्। अत्र भवती एकः गीतायाः कश्चित् भाष्यं वर्तते शङ्करानन्दी गीता वर्तते अतीव निर्विण्णानां विरक्तानां कृते। तत्र प्राणस्य प्राणवायोः प्राणस्य सर्वव्यापकत्वे किं प्रमाणम्? तत्र अनेन उदाहरणं दत्तं यत् पुत्तलिकां निर्माय तस्यां प्राणप्रतिष्ठां विधाय देवदत्तस्य पुत्तलिकां निर्माय तस्यां प्राणप्रतिष्ठां विधाय इदानीं तान्त्रिकः सूच्या तस्य वेधादिकं करोति। सूच्या तस्य वेधं करोति। देवदत्तः स्वयम् अहमेव वित्तः इति भावयति।
अतीव पीडितः जायते। तत् कथं भवति? एक एव प्राणवायुः यः देवदत्तं व्याप्नोति सा एव ब्रह्माण्डव्यापिनी प्राणवायुः पुत्तलिकामपि व्याप्नोति। प्रतिष्ठायाः कृते सति। तो तत्र उदाहरणं दत्तं शङ्करानन्देन प्राणस्य सर्वव्यापकत्वे। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। प्रजवे चतुर्भिर्तत्र पाशाङ्कुशान्तरितशक्तिमनोपरस्तात् उच्चार्ययादिवसुवर्णगुणं सहंसं पश्चादमुष्य पदमुच्चरतु प्रयोग मन्त्रोऽयमित्थमुदितो ग्रहसङ्ख्यया वा। तत्र पाश अंकुश पाशः भवति, याम् अंकुशः भवति, क्रोम अनेन अन्तरितः शक्तिमनोः ह्रीङ्कारः यदि एवम् उच्चार्यते, वसुवर्णगुणं वसुवर्णाः भवन्ति अकजटतप यशादि यद्वा विलोमेन अत्र विलोमेन अत्र प्रोक्तम् अङ्गमन्त्राणां स्वरपुटितत्वं। तो वसुमन्त्राः गं खं कं पृथिव्यप्तेजोवायुवाकाशात्मने आङ्क्रों हृदयाय नमः। तेभ्यः अंशांशमत ओम आम स्वाहा, ह्रीं स्वाहा, क्रोम स्वाहा और यंग अमृताय स्वाहा। तत्र यम इति स्थाने बम स्यात् चेत् समीचीनं स्यात् समीचीनं प्रतीयेत। एवं राद्यक्षरयुक्ताभिः रादि अक्षर रकारस्य आदौ यकारः भवति यरलव। याद्यक्षरयुताभिः वैवस्वताद्याभिः सकृत सकृत हुत्वा ओम क्षं सं हं सह ह्रीं ओम इत्यक्षरैरपि तथा हुत्वा मूलेन उक्तसंख्यं जुह्यात् इत्यर्थः। प्रजेश हरिरुद्र ब्रह्म विष्णु एवं अस्य यन्त्रं निरूप्य तस्याभ्यन्तरे देव्याः उपासनादिकं कथं कुर्यात्, तदनन्तरं होम जप इत्यादि पुरश्चरणं कथं कुर्यात्, पुरश्चर्यायाः अनन्तरं भवति अस्य काम्ये अधिकारः। मृता वैवस्वता चैव जीवा प्राणः तथा आकृष्याग्रहणा चैव प्रमादा विस्फुलिङ्गिनी क्षेत्रज्ञप्रतिहारीति प्राणदूत्यश्चयादिकाः बद्धा साध्यं पाशबीजेन शक्य। अत्र मंत्रानुत्थरति आंग ह्रीं क्रोम यंग रंग लंगमं शं शं सं ओम क्षं सम हंसः ह्रीं। तो यं यम मृते मूर्ते अमुकस्य मृतात्मकान् प्राणान् इहारः। तत्र यदि प्राणानां सर्वव्यापकत्वम् एक कुणपं कुणपः नाम कुणपः भवति मृतकम्। मृतकशरीरे एकः धनञ्जय नाम वायुर्भवति। सा धनञ्जय मृतगात्रशोभादेः शोभादि कर्ता भवति धनञ्जय वायुः। धनञ्जय वायुः मृतकम् अपि न पुञ्जते। तो सा एकापि वायुः यदि गृहीता आकृष्टा तो तस्य जीवतः जीवितावस्थायां तस्य मृतकस्य प्राणाः प्राणपूर्यष्टकम् आकृष्टुं शक्यते। मृता वैवस्वता चैव जीवः प्राणः तथा मृतस्य मृतस्य अपि मृतके अपि यदि प्राणप्रतिष्ठा इत्यादिकं कुर्यात् चेत् स च जीवति। तर्हि एव मृतसञ्जीविनी विद्या इति प्रसिद्ध आगमेषु पुराणे इतिहासादिषु मृतसञ्जीविनी विद्या भवति। तो तत्र बद्ध्वा साध्यं पाशबीजेन शक्त्या पाशबीजम् आं शक्तिः ह्रीङ्कारः गृह्णन्नाकृष्याङ्कुशेनाथ यादीन् यरलवशसासाः इत्यादि बीजाक्षरानुच्चार्य अंकुशेन क्रोम बीजेन आकृष्य गृह्णन्नाकृष्याङ्गदूतीश्चोक्त्वा साधना माधधातुः। तत्र दूतयः एकैकस्याः वर्णाक्षरस्य यरलवादीनां दूतर्यः सन्ति। साध्यनामं गृहीत्वा धातून् एवं मन्त्रो यावदात्मा सवायं सुप्ते शेषजने निशीथसमये साध्ये स्वपित्यादरात् आरुह्य स्ववशं निधाय हृदये साध्याकृते कीटकम् बद्ध्वा तस्य निपीडमेव सहसा कालस्य यष्ट्या शिरः ताड्य क्षुभिताखिलेन्द्रियगणं साध्यं स्मरेत् साधकः। साधकः यस्य निग्रहादिकं कुर्यात् तं
एवं यदानीं सर्वोजना निषेधसमये स्वपिति तदानीं कः जागर्ति प्राणः अत्र एका युक्तिः वर्तते वेदान्तप्रक्रियासु प्राणः जागर्ति किन्तु प्राणः जडः प्राणावच्छिन्नं यत् चैतन्यं भवति तस्य चैतन्यं स्वतः प्राणः जडः अत्र उच्यते यदि प्राणः प्रसुप्तेऽपि यदि प्राणः जागर्ति सर्वेषां प्राणपानयोः सञ्चारः प्रसुप्तेऽपि भवति एव तो इदानीं प्रसुप्तस्य पूटलिका प्रसेविकां कश्चित् चौरः अपहरति तो प्राणः तं कथं न जानाति तर्हि एव न जानाति यतो हि प्राणः जडः तो प्राणस्य जडत्वे सति अपि प्राणावच्छिन्नं चैतन्यं भवति चैतन्यम् निषीधसमये साध्ये यदानीं साध्यः प्रसुप्तः तत्र आदरात् स्ववशं निधाय तम् आरुह्य हृदये साध्याकृते तत्र आकृतेः तत्साध्य आकृतेः निर्माय जीवं धातुं जीवं सपरिकरं हृदयाम्बुजे वायुना कमण्डले सङ्कोचितं कवलीकृत्य तत्र मयादिकदूती स्वस्य सम्बन्ध्याः साध्यस्य च अमुष्य नाम गृहीत्वा मृतात्मकान् प्राणान् इत्यादि क्रमेण उक्त्वा च शब्देन क्रियां चोक्ता पुनरपि साध्यनामादिकम् अमुष्य मृतात्मका प्राणा यप्राणा इत्यादि क्रमेण तथानन्तरं पुनरपि धातून्मृतादिश्च एवं पूर्वोक्तक्रमेण जीवादि आहरणार्थम् उक्त्वा इति अनुषञ्जते यदि एवं न भवति तो तत्र ये भवता केनचित् प्राणप्रतिष्ठा कारिता ये नारायण बलि नीरज भरद्वाज जी यदानीं जी जी प्राणप्रतिष्ठा ये अस्य नारायण बलिः भवता कदाचित् कारिता यजमानानां जी जी कार्य यजमानस्य यदानीं शरीरादिकं मृतकं न प्राप्यते नद्यां सः निमग्नः मृतः यद्वा वह्निना दग्धः यस्य शरीरं न प्राप्यते तत्र कुशमयीं पुत्तलिकां निर्माय तस्मिन् प्राणानां प्रतिष्ठा क्रियते न वा जी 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 उत्पल विधान में पुत्तलिका विधान कुशमयं नारायणबलिविधाने अत्र तु आगमिक तत्र अभिचारादौ साध्यस्य पुत्तलिका निर्मीयते यद्वा मृते तस्य पुत्तलिकां निर्माय तस्मिन् प्राणानाम् आवाहनं क्रियते यदि एवं न भवति प्राणानां सर्वव्यापकत्वे मृते मृगस्यपि प्राणाः और पुत्तलिकायां यदि आकृष्य तत्र प्रतिष्ठापयितुं न शक्यते तर्हि नारायणबलिः अपि मोघः स्यात् यतो हि नारायणबलिविधानं वर्तते अत एव नारायणबलि इत्यादौ मृदकस्य कुशपुत्तलिकायां तस्य प्राणानाम् आवाहनादिकं कृत्वा तत्रैव तस्य अन्त्येष्टिः क्रियते छेदनिकादीक्षायां तंत्रसारे यत्र साध्यः दूरस्थितः शिशुः यस्य दीक्षा भवति सः यदानीं तत्र न स्थितः दूरदेशवर्ती शिष्यस्य प्राणान् आकृष्य कुशमय्यां पुत्तलिकायां संस्थाप्य तस्मिन् दीक्षायाः कृते सति स च दीक्षितः मन्यते तस्यापि छेदनिका निर्वाणदीक्षा पुत्रगदीक्षा यत्किमपि दीक्षायाः यत्किमपि प्रकारः यादृशी अपि दीक्षा स्यात् तादृशी दीक्षा सफला भवति तो अत्र अतीव कौशलम् अपेक्षते दूरवर्तिनः पुरस्थितस्य दीक्षायां तु न किमपि प्रयासः किन्तु दूरवर्तिनः यद्दीक्षा भवति शिष्यस्य साध्यस्य तस्मिन् दीक्षा कर्तुः गुरोः महत् लाघवं पाठवम् अपेक्षते मन्त्रशास्त्रस्य सम्यग् अभिज्ञातः गुरुरेव एवं विधा दूरदेशवर्तिनः शिष्यस्य छेदरिकादि निर्वाणादि दीक्षां सम्पादयितुं समर्थः भवति किन्तु अत्र किं वर्तते क्षुभिताखिलेन्द्रियगणं साध्यं स्मरेत् साधक तस्य उच्चाटनादिविधौ वायुव्यग्नेन्द्र वारीमहेशक्रव्यात् सोमपरेतरान् मध्यगेषु स्थानेष्वेतेषु अष्टयादीन् सहंसान् वायु अग्नि यम निरति वरुण इत्यादि अष्टस्थानेषु दिक्षु यादीन् यरलव स हंस
अकार सकार युक्तान् यरलवा अत यरलवाः किं भवन्ति स्पर्शः नहीं कादय स्पर्श यरलवा अंतत्कार प्रयुणन तत्पर अंतस्थान अंतस्थान दिक्षु विदिक्षु अंतस्थान यरलव उपेतान् भावयित्वा तत्र भृङ्गान् ध्यायेत् स्वीय बिंदु प्रवस्थान् स्वबिंदु प्रबद्धान् भृङ्गान् प्राणादिवायवः अस्य अस्माभिः भृङ्गान् ध्यायेत् स्वीय बिंदु प्रबुद्धान् ये अस्य किं वज्रयान साधनमालायाम् अस्य बहवः प्रयोगाः सन्ति। वज्रयान साधनमालायाः अध्ययनावसरे अस्माभिः भृङ्गान् तत्र एतेषाम् अलयः अलिपङ्क्तिः श्वेतवर्णा अलिपङ्क्तिः साध्यशरीरे शरीरात् उत्क्रामन्ति तत्र प्रविशन्ति अत्र योषिताकर्षणादि बहुविधं वर्तते। वज्रयान साधनमालायाम् द्वित्रीणि साधनानि अस्य एवं विधा सन्ति। भृङ्गान् ध्यायेत् स्वीय बिंदु प्रवत्तान् स्वबिंदुभिः प्रपत्ताः भृङ्गावलीं भृङ्गाणां भ्रमराणां पंक्तिम् अत्र ध्यायेत्। प्राणजीव सर्वेन्द्रियाकर्षणार्थं केचित् यादीनां चतुरावृत्तिं वर्णयन्ति। अत्र केचित् अत्र प्रस्थानभेदाः अपि सन्ति। प्रपंच सारः अपि एकान्ततः आद्यशंकर भगवत्पूज्यपादानां कृतिः नास्ति। कथं नास्ति? यतो हि अत्र तन्त्रान्तरेभ्यः तन्त्राणि अधीत्य एकस्मिन्नेव स्थाने संगृहीतम्। अतः एव प्रपंचसारः अपि भगवत्पूज्यपादानां संग्रहग्रन्थ एव ये तत्र अस्य कृतिः भगवत्पादानां न मन्यते। न केषाञ्चित् साम्प्रतिकानां मते तु शङ्करभगवत्पादीया कृतिरेव नास्ति। तन्न यद्यपि अस्य संपादकत्वं तावत्तु भगवत्पूज्यपादानाम् एव वर्तते। अत्र प्राणजीवेन्द्रिय सामान्य तद्विशेषाणाम् आकर्षणार्थं केचित् पञ्चावृत्तिं वर्णयन्ति। प्राणसामान्य जीवेन्द्रिय सामान्य तद्विशेष प्राणविशेषणम् आकर्षणार्थं केचित् नवावृत्तिं वदन्ति। प्रस्थानभेदेन केषाञ्चित् चतुरावृत्तिः त्रियावृत्तिः एकावृत्तिः भवति एकावर्तिते मरिप्रयोगमन्त्रो भवति यादीनां त्रियावृत्तिः तत्र त्रियावृत्ति विधानम् और चतुरावृत्ति विधानं भवति प्राण जीव सर्वेन्द्रियाणाम् आकर्षणार्थम्। तत्र सिद्धान्तस्तु गीतोक्तम् एव। ये गीतायां ये वर्तते विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा वायुर्गन्धानिवाशयात्। ये संपूर्णं किं वर्तते? वायुर्गन्धानिवाशयात्। ये भवतः स्मर्यते बॉबी भट्ट किं नामधेय शिवं मुनिजी 15वें अध्याये उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा। तत्र उत्क्रमिष्यत्येवं भावात् उत्क्रम्य अंशं मादाय उत्क्रमिष्यत्येवं भावात् इति औडुलोमी आचार्यः मन्यते। औडुलोमी आचार्यस्य मते प्राणपुर्यष्टकस्य सूक्ष्मशरीरस्य उत्क्रान्तिः कथं भवति एनं सिद्धान्तं मादाय अत्र तान्त्रिकाणाम् आगमिकानां प्राणप्रतिष्ठा प्राणाकर्षणादि व्यापारः प्रवर्तते। प्राणसामान्य तत्र एकावृत्तिपक्षे त्रियावृत्तिपक्षे चतुरावृत्तिपक्षे पञ्चावृत्तिपक्षे एकावृत्तिपक्षे त्रियावृत्तिपक्षे केवलं साध्यस्य आत्मा भवति साधकात्मना एकी भवति। वीर्यः प्राणादिकं साधकस्य साध्यस्य जीवः एव तावत् आकर्ष्यते तद्भवति एकावृत्ति। तृतीयावृत्तिप्रसङ्गे भवति प्राणादिकाः साध्यस्य जीवः वीर्यः प्राणः और जीवः त्रिश्रीणां तत्र आकर्षणं भवति। प्राणजीव सर्वेन्द्रियाकर्षणार्थं चतुरावृत्ति प्राणस्य द्वितीयः जीवः तृतीयः इन्द्रियाणि एतेषाम् आकर्षणार्थं चतुरावृत्तिः। प्राणजीव इंद्रिय सामान्य तद्विशेषाणाम् आकर्षणार्थं पञ्चावृत्तिः।
प्राणसामान्य जीवेन्द्रिय सामान्य तद्विशेष प्राणविशेषाणाम् आकर्षणार्थं नवावृत्तिः भवति। एकावृत्तिः, त्रयावृत्तिः, चतुरावृत्तिः, पञ्चावृत्तिः, नवावृत्तिः इति नवावृत्ति इति आम्नायभेदेन प्रक्रियाभेदेन नवावृत्ति पक्षा द्व्यावृत्ति एकावृत्तिम् आरभ्य नवावृत्तिपर्यन्तानाम् अनुष्ठानं भवति प्राणादि आकर्षणे। मंत्रोक्तानां सर्वेषां प्रत्येकम् आकर्षणार्थं प्राणप्रतिष्ठायाः कालमा। तो ये प्राणप्रतिष्ठा कदानीं भवति? यदानीं प्राणः शरीरेण देहेन तादात्म्यपन्नः मनसा। अस्माकं मते जनानां मते तु देहशरीरपरिमितप्राणवायुस्वीकारात्, श्रीवैष्णवानां मतेऽपि देहपरिमित एव प्राणवायुर्भवति। किन्तु प्राणस्य वायुआत्मकत्वात् गुणः किं? स्पर्शः। स्पर्शस्य वायोः व्यापक सर्वव्यापकत्वात् प्राणवायुः यत्र यस्मिन् स्थले स्पृश्यते तेन सम्पूर्णं ब्रह्माण्डजातं सूत्रात्मा स्पृष्टं भवति। एवं कालेऽपि भवति। कालेऽपि येन यः सद्यो जातः ब्राह्मणबालकः पित्रादिभिः स्पृश्यते, पिताश्च जायमानः पितामहेन स्पृश्यते, पितामहस्तत् प्रपितामहेन, प्रपितामहवृद्धः प्रपितामहेन स्पृश्यते। एवं कृते सति यस्य कुले भवान् उत्पन्नः भविवट् ओ भविवट् जी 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 टॉमिटन तव गोत्रं किं वर्तते? भारद्वाज गोत्र। भरद्वाज गोत्रोत्पन्नः। तो एवं पूर्वहाणां परंपराया यावत् भरद्वाजः तावत् सर्वेभ्यः सर्वेपि स्पृष्टाः। जी अत एव उपनिषत्सु लिखितं प्राणा वै ऋषयः। प्राणः ऋषिर्भवति। ऋषिः री यद्यपि यत्र व्योत्पत्तिको अर्थः री गत्यर्थं भवति धातुः, अत एव गत्यर्थं प्राणाः सदैव किं गमनशीलत्वात् संचारवताम् एव ऋषित्वम् इति भवति। किन्तु तथापि पूर्वैः सर्वेभ्यः स्पृष्टः स्पर्शः वायोः प्राणात्मकः प्राणात्मनः वायोः स्पर्शः गुणः। अत एव यस्य कुले यस्य भरद्वाजादि ऋषीणां कुले वहन्तः उत्पन्नाः सर्वे तेभ्यः स्पृष्टाः। तर्हि एव जलादिभिः स्नानाङ्गतर्वणे सर्वेषां मरीचि पुलः क्रतुः भृगुः अंगिरसा वशिष्ठः जमदग्निः एतेषां तर्पणं क्रियते। तेषां तु मोघमेव जलं न उत्प्लाव्यते। इमे वायुआत्मना सदैव भवतां परितः स्थिताः सन्ति। द्विजस्य श्रूयतां, द्विजस्य अग्रे देवताः भवन्ति। अग्रे पृष्ठे भवन्ति पुरुषा पूर्वजाः पितरः पृष्ठभागे, दक्षभागे भवन्ति गुरवः ऋषयः, वामभागे भवन्ति मनुष्याः। तो एवं द्विजातिभिः यदि ऋषिः मनुष्य पितृ इत्यादि तर्पणं क्रियते जलेन तेन तेषां नूनं तृप्तिर्भवति। मंत्रोक्तानां सर्वेषां प्रत्येकम् आकर्षणार्थं प्राणप्रतिष्ठायाः कालं। प्राणप्रतिष्ठा कदानीं क्रियते? यदानीं सर्वो जनः स्वपि। यदानीं स्वपिति तर्हि प्राणाः जागर्ति। येषु सुप्तेषु जागर्ति भूतेषु परिनिष्ठिताः। लिखितम् अध्यात्मकस्क्व आदित्यहृदये। येषु सुप्तेषु जागर्ति प्राणात्मना भगवान् हृल्लेखात्मका भगवान् सूर्यनारायणः। यदानीं जनाः प्रसुप्ताः तदानीं स तु प्राणापानयो संचाररूपेण सदैव जागर्ति। प्राणप्रतिष्ठायाः सर्वोत्तमं कालं भवति यदानीं जनाः सर्वो जनः स्वपि। साधकः स्वयं पाशादिपक्षात्मना निष्क्रम्य साध्यं पाशेन बद्ध्वा। पाशादि पंचात्मना निष्क्रम्य स्वयं शरीरात् निर्गत्य साध्यं पाशेन आबध्य शक्त्या वशीकृत्य। पाशः नाम आम बीजस्य उच्चारणपूर्वकं ह्रीं बीजेन वशीकृत्य। ह्रीं बीजं भवति हृल्लेखा शक्तिबीजं। तेन वशीकृत्य अंकुशेन क्रों बीजेन आकृष्य तस्यन्तः प्रविश्य हृदयकमलमारुह्य सूक्ष्मेण अर्थात सूक्ष्म शरीरेण साध्यस्य
कमलम आरुह्य महाभृंगेन तम कवलीकुर्वन्। महाभृंगाकारः स्वात्मानं भृंग एकः भृंगी कीटः यद्वा भृंग भृंग इति भ्रमरपर्यायः अपि भवति। यद्वा भृंगी इति कश्चित् अपरः कीटः भ्रमर एव भृंग भवति। विषय भ्रमर एव संपदा भ्रमर इव भ्रमराकृतिः कृतिम् आसाद्य तत् कबलीकुर्वन् वशे निधाय साध्याकृतिः कीटकं न अत्र भृंगी नाम कीटविशेषः। आत्मानं साध्यशरीरे प्रविश्य भृंगीवत् यथा भृंगीकीटः भृंगी नाम भ्रमर भृंगी नाम कीटः अन्यं कीटम् एकस्मिन् प्रकोष्ठे निदधाति संस्थापयति। सद् भीतः त्रस्तः कीटः तन् भृंगी कीटम् एव मनसा संस्मरन् तादात्म्यापन्नः सन् स्वयमपि भृंगी भवति। अस्य भृंगी कीट न्यायः इति आगमशास्त्रे अन्यत्र साहित्यादौ प्रसिद्धम्। तो स्वयं स्वात्मानं महाभृंग रूपेण कवलीकृत्वा वशे निदधाय और साध्यं कीट रूपं भावयित्वा स्वशरीरात् निष्क्रम्य साध्य शरीरं प्रविश्य तस्य हृदयकमले स्थित्वा भृंगी नाम कीटं आत्मानं भृंगी कीटवत् ध्यात्वा साध्यं कीटवत् ध्यात्वा। तो यथा भृंगी इत्यस्य भिया कीटः भृंगी एव भृंगी इति नामधेयं ध्यायन् भयवशात् भृंगीरूपेण परिणमति स्वात्मानं। तथैव स तु भृंगीकीटः साध्यः भ्रमराकृतिः भृंगाकृतिः जायते। प्रागेव साध्यप्रतिकृतेः हृदये प्राणप्रतिष्ठायन्त्रं लिखित्वा। तो तत्र यस्य हृदये प्राणप्रतिष्ठा मन्त्रं लिख्यते तत्र किञ्चित् कीटादि सजीवं निक्षिप्य आच्छाद्य प्रयोगारम्भणीयः इत्युक्तम्। तो अत्र तन्त्रशास्त्रे लिखितं साध्यस्य प्रतिकृतेः पुत्तलिकां निर्माय तस्य हृदये प्राणप्रतिष्ठायन्त्रं पूरा प्रोक्तम् आं ह्रीं क्रों तन्त्रं षट्कोणेषु ब्रह्मा विष्णु रुद्रः और गौरी पार्वती और लक्ष्मी एवं षट्कोण यंत्रं विलिख्य तस्य अग्रे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुण्डा महालक्ष्मी अष्टकोणं निधाय तदनन्तरं दिक्षु विदिक्षु च इंद्र अग्नि यम निरति वरुण वायु सोम ईशान ब्रह्मा विष्णु एवं विलिख्य तत्र संस्थाप्य पुत्तलिकाया हृदये संस्थाप्य तो तत्र किंचित कीटादि सजीवम् अपि निक्षिप्यते। तत्र प्रयोग आगमशास्त्रे गुरुवाक्यम् एव प्रमाणं भवति। तत्र कीटम् इतस्ततः गृहीत्वा तं कीटं तस्य पुत्तलिकाया हृदये संस्थाप्य और प्रयोगः आरम्भणीयः। तं च केचन तं च इत्यादिना कालदण्डेन ताडयित्वा तस्य बोधनमुक्तम्। कालदण्डेन तस्य ताडनं कृत्वा तस्य बोधनं क्रियते तस्य कीटस्य, अन्यथा प्राणप्रतिष्ठाया आयोगात्। यदि तत्र पुत्तलिकायाः हृदये जीवितं कश्चित् कीटादिकं न स्थाप्यते हृदये पुत्तलिकायाः हृदये तावत् प्रतिष्ठा न भवति इत्येव ऊहनीयम्। तं च इत्यादि कालदण्डेन ताडयित्वा तस्य बोधनम् इत्यादिकम् अधीतं। स्वहृदये साध्यहृदये पुत्तली हृदये च मृतादिदूतीनां स्थानमाह। इदानीं कति जाताः स्वहृदये अर्थात प्रयोगकर्तुः हृदयं, साध्यहृदये तत्र यः मृतः कुणपः प्रसुप्तः वा अत्र स्वापकाले, और पुत्तलिकायाः हृदये मृतादिदूतीनां स्थानम् आह। मृत इत्यादि दूतीनाम् अग्रे प्रसंगः येषाम् अविधानानि अग्रे वक्ष्यति। एतेषां स्थानानि भवन्ति। तत्र मृतादिदूतीनां स्थानमाह वायव्येति यादीन् सहंसान् भृंगान् ध्यायेत। तो यकारादिवर्णान् अर्थात् यर ल व स भृंगाकृतयः
भृङ् अत्र भ्रमर एव। एकः भृङ्गीकीट अपि भवति। भृङ्गीकीटन्यायेन अत्र अस्य द्वित्रा प्रयोगा वज्रयानसाधनमालायाम् आसन्। भवता स्मर्यते अस्माभिः दिवाकरमावागा सन्ति किं क्वचित् प्रस्थिता वा? तत्र श्वेतवर्ण तत्र किन्तु अत्र यरलव इति अन्तस्थानाम् एव भृङ्गीरूपेण भृङ्गरूपेण ध्यानं क्रियते। किन्तु वज्रयानसाधनमालायां श्वेतवर्णभ्रमरपङ्क्तिः अकारादि स्वराणाम् एव तावत् एतेषां साध्य इत्यादि योषिदादि आकर्षणे योषितवशीकरणे एतासामेव ध्यानं भवति। किञ्चिदेव भेदः वर्तते। तो एवं मन्यते यत् बौद्धादिभ्यः वज्रयानिभ्यः अस्मदादीनां तन्त्रात् एव ये प्रक्रियाः तत्र अधिगताः। यदि तत्र कालदण्डेन कीटः जीवन कीटः पुत्तलिकाया हृदये न स्थाप्यते तर्हि प्राणप्रतिष्ठा न भविष्यति। स्वहृदये साध्यहृदये पुत्तलिकाया हृदये मृतादिदूती स्थानम् आह। स्वीयेऽप्येयं संस्मरे धृत्सरोजे भृङ्गीरूपात् निर्गतान् श्वासमार्गैः। स्वशरीरे ध्यानं कथं भवति? श्वासमार्गेण भृङ्गाकारेण यललवादिवर्णाः निर्गच्छन्ति इति ध्यायेत्। भृङ्गीरूपान् निर्गतान् श्वासमार्गैः साध्याब्जस्थान् साध्यस्य हृदयकमले स्थितान् चञ्चरीकान् गृहीत्वा स्वीयं तत्र चञ्चरीकान् तत्र साध्य हृदये ये चञ्चरीकारूपेण प्राणाः सन्ति तान् गृहीत्वा पुनः स्वीयं स्थानं नासारन्ध्रेण पुनः आत्मसात् अभ्यन्तरे संस्थाप्य स्वहृदये स्थापयेत्। बीजानि रक्तानि तु वश्यकर्म। तो यरलवादि बीजाः आंध्रीं ग्रौम् इत्यादि बीजाः वश्यकर्मणि रक्तवर्णाः अम्भोधराभाण्यविचारकाले अविचारे मेघसदृशं कृष्णवर्णानि वर्णं भवति। धूम्राणि विद्वेषविधौ सहोमे। यदानीं विद्वेषणादिकं करणीयं तदानीं धूम्रवर्णानि आं ह्रीं क्रों यरलव इत्यादि हकार सखंस इत्यादि बीजानां धूम्रवर्णं धूम्रवर्णं वर्णाः बीजाः ध्यायन्ते। विद्वेषविधौ सहोमे पीतानि। विद्वेषणाय धूम्रवर्णम् और होमे पीतवर्णम स्तंभने पीतवर्णम ये कदानीं ध्यायते सहोमे होमादि प्रसंगे। अथवा साध्य प्राणान् मण्डूकाकारधारिणो ध्याया। द्वितीयः प्रयोगः वर्तते। साध्यस्य प्राणान् मण्डूकसदृशाः जाताः। प्राणाः नासारन्ध्रात् बहिर्निर्गत्य मण्डूकाकारा जाता। स्वीयान् भुजगाकारान् विचारादौ निशंस कर्म विधौ। साधक प्राणाः मंडूकाः और ये भुजगाकारा स्वकीयान् प्राणान् ध्यायमानाः। तो यदा व्यालः मंडूकान् भक्षयति एवं साध्य प्राणान् मंडूक सदृशान् साध्य प्राणान् भुजगाकारेभ्यः स्वप्राणेभ्यः भक्षमाणं विधाय निशंस अर्थात् मारणादि कर्मसु तत्र सिद्धिर्भवति। प्राणप्रतिष्ठा कर्म इवं विधाय एकादशावरं पुत्तल्यादौ खचितेवा तांस्तु संस्तंभयेत ध्रुवा। प्राणप्रतिष्ठा एवं प्राणप्रतिष्ठा कर्मं विधाय एकादशावरं किम्? एकादश इत्यस्मात् अवरं न्यूनम् अर्थात् 10 प्राणः। एकादश 12 इति तु न पाठभेदात् किञ्चित् वरम् एकादशवारं यस्य विवरणे अवलोक्यते जी जी एकादशावरम् एकादशवारम् इति वा तत्र किञ्चित् इत्येन इमं प्रिण्ट् टु टी शर्ट् प्राणप्रतिष्ठा कर्म एवं विधाय एकादशावरं यद्वा एकादशवारं प्राणप्रतिष्ठा
स्थापित एकादशावरं तत्र एकादशवारम् एक त्रि पंच नव और एकादश पंच नव नव पर्यन्तं तत्र एवम् आहत्य भवन्ति एतावदेव पुत्तल्यादौ स्वचित्ते वा तांस्तु संस्तम्भयेत् भुवा भुवा पृथ्वी बीजेन पुत्तल्यादौ स्वचित्ते वा स्वचित्ते च अत्र तु पुत्तल्यां साध्यहृदये स्वहृदये और दूती तत्र दूती इत्यादिषु संस्तम्भनं कुर्यात् आकृष्टानां साध्यदेशादसूनां पुत्तल्यादौ अप्ययं स्यात् प्रकारः किन्तु स्वीये हृदसरोजे प्रवेशो वश्याकृष्ट्योरेव नात्रा विचारे साध्यदेशात् प्राणानामाकर्षणे पुत्तल्यादौ अपि एवमेव विधानं वर्तते किन्तु यदानीं तत् केवलं वशीकरण और आकर्षण एषु एव कर्मसु एवं पुत्तली और साध्यदेशात् प्राणानाम् आकर्षणं क्रियते अभिचारे एवं न क्रियते अभिचारे पद्धतिः भिन्नप्रकारा भवति तदग्रे वक्ष्यते ग्लौम् इत्यादि बीजानां विनियोगपूर्वकं भवति पाशाद्यत्रिकयुक्तमूलहृदयभ्रूमध्यसूत्रायिता सागनिः साध्यललाटरन्ध्रमपथो व्यामूलमाजग्मुषी योन्यात्मा हृदयब्जमेव मनिषं भामत्यसौ चिन्तिता शक्तिर्जन्मशतान्यपीह वशयेत् साध्यं तथा आकर्षयेत् जन्मशतान्यपीह वशयेत् एक शत जन्म पर्यन्तम् अपि यदि शक्तीनाम् एवं विधः आकर्षणं कर्तुं शक्नोति यदि पाशः त्रिकयुतं पाशादित्रिक आम् ह्रीं क्रोम् इति बीजाक्षरपूर्वकं मूल हृदय मूलाधारे आम् हृदये ह्रीं भ्रूमध्ये क्रोम् सूत्रायिता साग्निः साध्यललाट स्वशरीरे और साध्य शरीरे भी एवं ध्यायन् ललाटरंध्र पथको व्यामूलमा जगमुषी योन्याम् आत्महृदब्जमेव मनिषम् योन्यां त्रिकोणे आत्महृदये स्वहृदय कमले अनिशं यः एवं भ्रामत्यसौ चिन्तिता एवं स्वशरीरे यः भावयति शक्तिर्जन्मशतान्यपीह वशे शतजन्म पर्यन्तं शक्तयः तस्य साधकस्य वशगाः भवन्ति और यत्र क्वापि आकर्षयितुम् इच्छति तत्र आकृष्टाः भवन्ति प्राणप्रतिष्ठा विधिरेव मुक्तं सांगस्य योगो विनियोगयुक्तः अस्मिन् प्रवीणो गिरिकाननादीन् प्रचालयेत् किं पुनरात्मयुक्ताम् प्राणप्रतिष्ठा विधानस्य अत्यधिकं महात्म्यम् अत्यधिकम् उच्छ्रयन् भगवत्पादः कथयति यत् सांगः सयोगः विनियोगपूर्वकं प्राणप्रतिष्ठायाः विधानं यत् अस्माभिः प्रोक्तं तस्य अनुष्ठानेन अस्मिन् प्रवीणः सिद्धः साधकः गिरिकाननादीन् अपि प्रचालयेत यतो हि प्राणशक्तिः सर्वं व्याप्नोति जडञ्च व्याप्नोति अजडञ्च व्याप्नोति ललिता सहस्रनामसु वर्तते चित्शक्तिः चेतनाकारा जडशक्तिर्जडात्मिका तो जडस्य जडत्वहेतुभूता शक्तिः अपि प्राणेनैव भवति प्रायशः ये लोष्टपाषाणादौ प्राणः न भवति इति जनेष सर्वेषां प्रवादः वर्तते एकः कश्चित् समाजविशेषस्य केचन पुरोधा विवदन्ति स्म यदि लोष्टे पाषाणे प्राणाः सन्ति तो इति अस्मदादि प्राणवताम् इव तेषाम् इतस्ततः चालनं कथं न भवति एकः किमासीत् प्रतिमा किमासीत् अवतार प्रहार और अन्यत् किमासीत् येषां केषाञ्चित् परिवादः वर्तते प्रतिमासु ये प्राणप्रतिष्ठा न भवति प्राणजडत्वं भवति यदि प्राणप्रतिष्ठायाः अनन्तरं ते अस्मदादिषु इव चैतन्याः कथं न भवन्ति प्रतिमादयः तो तत्र विवदति स्म एषु अपि प्राणः व्याप्नोति समष्टि ब्रह्मांड व्यापक सूत्रात्मा आब्रह्मन् स्तंभ पर्यन्तान् व्याप्नो स्तंभः कीटः तर्हि जडान् अपि व्याप्नो
जडस्य जडत्वहेतुभूता शक्तिरपि प्राणशक्तिरेव तत्र व्याप्नोति। नो चेत् जडेभ्यः रसायनेभ्यः चैतन्यस्य चिकित्सा कथं भवति? अभिमन्त्रितेन जलेन तत्र बाधादि नाशः कथं भवति? तो यतो हि प्राणशक्ति पंचभूतान् पंचतन्मात्रान् ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि अंतःकरणचतुष्टयं सर्वं व्याप्नोति। सर्वं प्राणेन प्राण अप्सु प्राणा प्रतिष्ठिताः। अथर्ववेदे वचनं वर्तते। क्यों जी रामचंद्र महाभागा? एवम् आचार्य। अप्सु प्राणा प्रतिष्ठिताः। एता आप तत्र अंतर्यामितया प्रविष्टः। पृथिव्यादिषु यः अंतर्यामी प्रविष्टः स च प्राणात्मकः। तस्य चैतन्येन कापि बात। तत्र ईक्षत्यादि अधिकरणे बहुशास्त्रार्थः प्रवृत्तम्। तत्र एवमेव प्राप्यते यद् जडेषु लोष्टपाषाणादिषु अपि प्राणस्य व्याप्तिरभूत्। सर्वव्यापकस्य प्राणस्य लोष्टपाषाणादीनामेव अवच्छेदकत्वं न सिद्ध्यति। कथमपि युक्त्यापि न सिद्ध्यति, वर्ण च भवति। चितेरेव जडत्वेन भासमानत्वात् असमानत्वात् चैत्यमानेषु प्रतिविज्ञासूत्रमपि वर्तते। चैत्यमानेषु देहादिषु चिदात्मैक्यप्रतिपत्तिदार्ढ्यम् एव जीवन्तु। चिदात्मैक्यप्रतिपत्तिदार्ढ्यं लोष्टपाषाणादिषु प्रतिमादीनां तु का कथा? प्राणप्रतिष्ठां विना एव लोष्टपाषाणादिषु प्राणस्य व्याप्तिः भवति। इदानीं वैज्ञानिकैः अपि तत्प्रोक्तं। तेषु बहु ये ऊर्जा वर्तते, तस्य परमाणु इत्यादीनां यत् चालनं भवति अहर्निशं, तत् प्राणशक्तिं विना भवितुं शक्नोति किम्? प्रतिष्ठितासु मूर्तिषु, विधिवत् प्रतिष्ठितासु मूर्तिषु प्राणाः भवन्ति इति न कस्यापि न कोऽपि न कापि शङ्कावसरः। न कापि शङ्कावसरः। ये साधुप्रयोगः किं भवति? न कोऽपि शङ्कावसरः, न कापि न कोऽपि शङ्का अवसरः। स्वामिपद कोऽपि। अवसर इति विशेषणं। कोप अवसर पुल्लिङ्गः तथा। इति प्रपञ्चसारपटले। अच्छा, अस्मिन् प्रवीणो गिरिकाननादीन् प्रचालयेत् किं पुनरात्मयुक्ता। आत्म यदि आत्मनः सञ्चालने तु का कथा? गिरिकाननादीन् अपि चालयितुं शक्नोति। इति पद्मपादाचार्यकृते प्रपञ्चसारविवरणे 35 पटलः। 36तमे पटले सन्तानसंसिद्धिसमाकुलितचेतः तत्र पुत्रादि पुत्रलाभाय आगमिकः प्रयोगः वर्तते। तत् स्वाध्यास्यामः। ओम नमो हम पदार्थाय। अत्र नित्या षोडशी कारणवे एकैकस्य बीजस्य अनुष्ठानप्रकारं विचार्य तदनन्तरम् आहत्य यत् अनुष्ठानप्रकारं भवति तस्य बहुमाहात्म्यम् उच्छ्रितम्। बीजेन त्रयाणां व्यस्तोपासनम् उक्त्वा सम्प्रति समस्तोपासनम् आह। समस्तोपासनेन किं भवति? जन्ममण्डलहृतपद्ममुखमण्डलमध्यगा एवम् अथ विद्या येन विद्येयं परिपूर्णा विचिन्त्यते। परिपूर्णा नाम एकस्तु परिपूर्णा विद्यां विशिंशति, अपरः परिपूर्णा नाम संपूर्ण बीजत्रयात्मका विद्या यद्वा कूटत्रयात्मिका विद्या येन विचिन्त्यते। जन्ममण्डल नाभि कंद नाभि हृदय मूल कंद नाभि हृदय कंठतालु भ्रूमध्य और ललाट सहस्रार इत्यादिषु केवलैव महेशानि पद्मराग समप्रभा अरुणवर्ण येन समस्त विद्या सर्वेषामैव त्रयाणां बीजानां व्यस्तोपासनं येन क्रियते तस्य अष्टविधम् ऐश्वर्यं स्फुरति। अष्टविधम् ऐश्वर्यं तस्य ज्ञायते, तद्दिन प्राप्यते। पद्मराग समप्रभा मूलहृदय भ्रूविलेषु वर्णत्रय भावनात्र संप्रदाय अनुरोधेन एके तत्र किं वर्तते? ऐन्द्रस्यैव शरासनस्य ददति मध्ये ललाट प्रभा वाग्भव बीजस्य ललाटे और क्लीं बीजस्य मूर्धनि शौक्लीं कान्तिमानुष्णगौरिव शिरो ध्यायन्ति मूर्धनि स्थितां। शौक्लीं इत्यस्य शौ इति अत्र क्लीं बीजस्य मूर्धास्थाने और एषासौ
एषासौ त्रिपुरा हृदि द्युति ऋगोष्णांशोः सदा स्थिता हकार स्थितः सकार इत्यस्य हृदयकमले एवं भवति लघुवाचार्यमते बीजत्रयाणाम् उपासना स्थानानि किन्तु अत्र अर्थरत्नावलीकारेण अस्य ऋजुविमर्शनीकारमते और ग्रंथकारमते जन्म मूलाधारे हृदये और मुखमंडले यदवा ललाट भ्रूमध्ये पद्मराग समप्रभा बीजत्रयाणां चिन्तने कृते सति अणिमादि गुणाष्टकोपेता विभूतिः प्राप्यते अथवा येन विद्येयम् इत्यारभ्य अष्टगुणमैश्वर्यम् अचिरात् स प्रवर्तत इत्यन्तः श्लोकः समस्तमूलविद्या साधनप्रकारोपदेशपरः एकैकं कृत्वा एकैकं तव देवि बीजमनघं सप्यञ्जनाभ्यञ्जनम् एकैकं कृत्वा व्याख्यातं खण्डत्रये इदानीम् आहत्य सम्पूर्णायाः विद्यायाः अनुष्ठानप्रकारं प्रतिपाद्यते अस्यायमर्थः प्रथमबीजं ज्वलदकालानलाभं मूलाधारे शिखारूपं शक्तिः केवल पद्मरागवर्णा भ्रूविलव्याप्यां तारतीयं बीजं रक्तपारदसन्निभं रक्तपारदः मन्ये माणिक्यं भवति ध्यात्वा तस्य शिखारूपां परां शक्तिं पूर्ववत् पद्मरागवर्णां पङ्कजकर्णिकापर्यन्तं ध्यायेदित्यर्थः अथवा निष्कीलकसम्प्रदायानुरोधेण तु बीजारूपां कुलशक्तिं केवलं पद्मराग बीजरूपां कुलशक्तिम् आहत्य त्रयाणां बीजानां पद्मरागैकवर्णाम् आमूलम् आमस्तकं ध्यायेत लौहित्यमित्येतस्य सर्वस्य विमर्शः एवं भावनोपनिषद रीत्या त्रयाणाम् एव लौहित्यं ध्यायेत विमर्शात्मकत्वात् लौहित्यं ध्यायेत तस्यैवं चिन्तयतः साधकस्य अचिरादेवष्टगुणमैश्वर्यं सम्पद्यत इति वाक्यार्थः तत्र आगमवाक्यत्वात् नात्र कापि किमपि विचारणीयं तत्र अत्र बहु स्वपार्श्वात् किमपि न युज्यते मनसा संस्मरत्यस्य यदि नामापि साधक अस्याः विद्यायाः यदि नाममात्रम् अपि मनसा संस्मरति दिव्याः पर्यायेषु त्रिपुरा यद् शक्तिः कुण्डलिनीति विश्वजननव्यापारबद्धोद्यमः ज्ञात्वैथम् अस्य शक्तिः कुण्डलिनी विश्वजननव्यापार विश्वजननी सकलजननी यद्वा वामा ज्येष्ठा रौद्री अंबिका इत्यादीनां स्मरणमात्रेणैव मातृचक्रस्य विदितो भवति प्रिये मातृचक्रस्य विदितः अत्र अस्य द्विप्रकारो अर्थः स्फुरति मातृचक्रस्य विदितः मातृचक्रं तं जानाति मातृका किं तत्र योगिन्यः ब्राह्म्यादियोगिन्यः अपि मातृका इति पदेन निर्दिश्यन्ते यतो हि ता एव योगिन्यः अकारादि अष्टवर्गाणाम् अधिष्ठात्र्यः तत्र केषाञ्चित् मध्ये योगिन्यः डरलकसाः इत्यादि योगिन्यः अपि एषु अपि मातृकाक्षराणां समन्वयः भवति अतएव मातृकाक्षरा मातृकाचक्रस्य विदितो भवति यद्वा मातृकाचक्रस्य ज्ञाता भवति विदितः ज्ञाता भवति एवम् अन्वयः सम्यक् पदसंगति सम्यक् न वा रामचंद्र बाबा एवमेव मातृकाचक्रं तं जानाति एवं विधं साधकं जानाति मातृकाः यतो अग्रे वक्ष्ये तत्रापि वर्तते परात्रिशिखायां योगिनीनां भवेत् प्रियः शाकिनी कुलसामान्यम् अनेन वशतामेति मन्त्रमुद्रा गणं योगिन्यः भवेत् प्रियः योगिन्यः तं जानति अर्थात् मातृकाचक्रस्य विदितो भवति मातृकाचक्रं तं जानाति तं साधकं जानाति अथवा श्लेषपक्षे मातृकाचक्रस्य विदितः ज्ञाता भवति यदैव जपते विद्यां महात्रिपुरसुन्दरीं तदैव मातृकाज्ञा संक्रामत्यस्य विग्रहे अस्य शरीरे यत् अंतर्मातृका बहिर्मातृका यत् न्यासः अस्माभिः क्रियते तत्र ये साधकाः अनवधानपूर्वकं न्यासादिषु प्रवृत्ताः ते न्यस्ते सति तत्रैव विस्मार्यते अं हृदयाय नमः अहं शिरसि स्वाहा अं नमः ईं नमः ईं न नेत्राभ्याम् ॐ न कर्णयोः ह्रीं ह्रीं कपोलयोः ह्रीं ह्रीं इत्यादि न्यासस्थानेषु मातृकासु न्यस्तासु सत्सु
तत्क्षणात् विस्मर्यते। किन्तु यदि विद्यायाः जपः क्रियते मातृकायाः आज्ञा सङ्क्रामति। यस्य विग्रहे अन्तर्मातृका बहिर्मातृका एतासां मातृकाणां सङ्क्रमणं भवति। अत एव चण्डीपाठस्य पूर्वमपि मातृकान्यासः अवश्यमेव करणीयः। मंत्राणां मातृका देवी ज्ञानानां ज्ञानरूपिणी ज्ञानानां चिन्मय शब्दानां किं वर्तते भोवी देवी अथर्वशीर्षे मंत्राणां मातृका देवी ज्ञानानां ज्ञानरूपिणी शब्दानां चिन्मयातीता शून्यानां ज्ञानां शून्यसाक्षिणी। तो एवं शून्यानां शून्यसाक्षिणी इति पर्यन्तं भगवती एव मातृकादिरूपेण विलसति। देव्याः स्मरणेन बीजाक्षराणां स्मरणेन मातृकाणां स्वशरीरे यथास्थानम् आज्ञायाः सङ्क्रमः भवति और विधिपूर्वकं मातृकान्यासे कृते सति मातृकाणां तत्र किं भवति विदितः। मातृका यो वा त्रिपुरसुन्दरीं विद्यां यदा जपते जपसमकालिके तो हि त्रिपुरसुन्दर्याम् अत्र एक भुवनेश्वरी रहस्ये एकाः विचित्रा जपपद्धतिः वर्तते। आदौ वाग्भवम् ऐम् इति उच्चार्य ऐं ओं मां ईं मीं मों मों ह्रीं ह्रीं लिरीं लिरीं ऐं मां मौ मौ मं मः कं खं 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 छं छं झं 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 सं ठं ढं ढं णं टं ठं टं ढं णं ठं ठं ढं तं थं पं फं पं भं भं चं छं जं तदनन्तरं क्लीं झं यं टं ठं ढं ढं णं टं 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 ढं णं पं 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 मं यं रं लं वं शं शं सं हं लं शं सस्। एवं पृथ्वीधराचार्य प्रणीते मातृका अस्मिन् श्लोके भुवनेश्वरी स्तोत्रे मातृकाणां जपविधिः वर्तते। अनया रीत्या यदि जप्यते तो त्र्यक्षराणां बालाम्बिकायाः बालायाः बीजत्रयाणाम् उच्चारण समकालिकम् एव सर्वासां मातृकाणां स्वशरीरे न्यासः आवेशः सङ्क्रामः जायते। तो यदि इति प्रोक्तं यदा वाचः युवा त्रिपुरसुन्दरीं विद्यां यदा जपसमकालिक एव तदैव अस्य जपितुर्देहे जापकस्य जपितुर्देहे ब्राह्म्यादिशक्तिचक्राज्ञा निवसन्ति इत्याह यदैवेति आज्ञा पंचप्रकारा मंत्रसिद्धिः अस्य पंचप्रकार आज्ञायाः सर्वासां सर्वशक्तीनां योगिनीनां भवेत्। ये परात्रिशिकायाम् अपि यस्य श्लोकः अस्य एवं वर्तते। पुत्रवत परमेशानि ध्यानादेव हि साधकः। केवलं ध्यानमात्रेण योगिनीनां प्रियः भवति। योगिन्यः पुत्रवत् यथा माता सत्योजातं शिशुं माता यत्नेन पालयन्ति तद्वत् मातृकाक्षराणाम् अधिष्ठात्र्यः ब्राह्म्यादिदेव्यः अस्य बालाम्बायाः साधकं बालाम्बायाः जपादिषु निरतम् एवं पालयन् पुत्रवत् परमेशानि ध्यानादेव हि साधकः। किं वर्तते दीर्घौ लम्बावती स्थूलौ तावतीव मनोहरौ भक्तान् सम्पाययेद्देवी सर्वकामदुहौ स्तनौ यदो माता अर्वकं स्तनं पाययति एवं चण्डीपाठेऽपि वर्तते। भक्तान् सम्पाययेद्देवी सर्वकामदुहौ स्तनौ सर्वकामदुघं स्तनं भक्तान् देवी पाययति इति। ये केवलं तत्र ये उक्तिमात्रं वर्तते। अन्यथा तु योषितस्तन्यं क्षीरं पीत्वा पुनः उपनयन संस्कारः विधीयते। मातु यद्वा यस्य कस्यापि योषित स्तनं पीत्वा पुनः तस्य संस्कारः उपनयन संस्कारः स्यात् इति तस्य प्रायश्चित्तं भवति। अद्य तावता विरमिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभास। चल नारायण प्रणन्ते सांपं नमो नारायण। नंतर स्वामी त्यांना नमो नारायण। नारायण। प्रणाम स्वामी जी।